नमस्ते मित्राणि शुभसन्ध्या। OSSTT विंशति एकविंशतिवर्षस्य ये विद्यार्थिनः सन्ति तेषां कृते अद्य वयम् अत्यन्तं महत्त्वपूर्णं सत्रम् अत्र चर्चां कुर्मः। प्रतिवर्षम् एतस्मात् सन्दर्भात् प्रश्नद्वयं निश्चयेन भवति। यदि भवन्तः विगतवर्षस्य 2016-18 अथवा विंशति 2020-20 वर्षस्य यदि OSSTT प्रश्नपत्रं पश्यन्ति तत्र एतस्मात् सन्दर्भात् अवश्यं न्यूनातिन्यूनप्रश्नद्वयं निश्चयेन भवति एव। अतः तत्सर्वम् आधृत्य अद्य एव वयं एतस्मिन् सन्दर्भे चर्चां कुर्मः भाषापरिवारविषये। यत्र पुनश्च संस्कृतभाषायाः महत्त्वं विषये अपि सामान्यरूपेण अपि चर्चां कुर्मः। पुनश्च विगतवर्षेषु अपि ये प्रश्नाः आसन् तेषां विषये अपि चर्चां कुर्मः। तर्हि प्रारम्भं कुर्मः एव। अस्माकं ये खलु भाषाविज्जनाः सन्ति अथवा भाषावैज्ञानिकाः सन्ति ते विश्वस्य भाषाम् एकत्रीकृतकर्तुं भारतीयो भाषापरिवारः एवं प्रकारेण एकं समूहं ते निर्माणं कुर्वन्ति। यत्र भारतीयभाषाः सन्ति पुनश्च यूरोपीय प्रदेशे खलु भाषाः सन्ति तान् आहत्य भारतीयपरिवारस्य निर्माणं कुर्वन्ति। भारतीयपरिवारः शतं वर्गः पुनश्च केण्टं वर्गः एवं प्रकारेण वर्गद्वयेषु एव विभक्तः एव। प्रारम्भिकसमये अस्ति शतं वर्गः, अन्य एकः वर्गः अस्ति केण्टं वर्गः इति। यदि सामान्यरूपेण केण्टं वर्गविषये यदि पश्यामः, केण्टं वर्गः अपि त्रिषु भागेषु विभक्तः एव। कैलटिक् शाखा पुनश्च ग्रीक् शाखा इतोपि इटालिक् शाखा। इटालिक् शाखा इत्युक्ते इटाली प्रदेशस्य भाषा, इटाली प्रदेशे देशे या भाषा प्रचलिता इटालिक् भाषा शाखा अथवा इटालिक् भाषा भवति। पुनश्च ग्रीक् प्रदेशे ग्रीक् देशेषु याः भाषाः प्रचलन्ति ताः भाषा भवति ग्रीक् शाखा मध्ये आगच्छति। किन्तु अन्ते यदि वयं पश्यामः उन्नतभाषा या इति वदामः, विश्वस्तरीया भाषा प्रचलति अर्थात् कैलटिक् शाखा इति वदामः। कैलटिक् शाखायाः शाखा मध्ये जर्मनी भाषा पुनश्च इङ्ग्रजी भाषा एव सन्ति। प्रश्नः कदाचित् भवितुम् अर्हति एव, इङ्ग्रजी भाषा कस्याः शाखायाः अंशः इति। तत्र वक्तुं शक्नुमः एव कैलटिक् शाखा इति। एतत्तु सामान्यरूपेण आसीत् एव अस्माकं प्रायः केण्टं शाखा केण्टं वर्गसन्दर्भे। इदानीं पश्यामः वयं शतं वर्गसम्बन्धे यः अंशः अस्ति एव। शतं वर्गं पश्यन्तु, शतं वर्गः भवति भारतीय इरानी शाखा इति। पुनश्च भारतीय इरानी शाखा अपि भागद्वयेषु एव विभक्ता भवति। एका अस्ति इरानी शाखा मध्ये पश्यन्तु, इरानी भाषा इरानी शाखा अस्ति ट्यूटानिक् शाखा भवति, प्राचीन फार्सी अस्ति, आधुनिक फार्सी भवति। एवं प्रकारेण इरानी शाखा अत्र अस्ति। तथैव भारतीय शाखा मध्ये का भारतीय भाषा सन्ति तदेकवारम् अत्र पश्यामः। भारतीय भाषावर्गः एतद् भवति एव। भारतीय भाषावर्गः किं भवति? भागद्वयेषु एव विभक्तः एव। एका अस्ति आर्यभाषा, अन्य एका अस्ति द्राविडभाषा। अत्र आर्यभाषा अपि त्रिषु भागेषु विभक्तः एव। उत्तरीयभाषाः, पूर्वीयभाषाः, पश्चिमीयभाषाः। किन्तु दक्षिणक्षेत्रे यदि पश्यामः, दक्षिणक्षेत्रे द्राविडभाषायाः प्रभावः अस्ति। किन्तु पूर्व उत्तर पश्चिम एषु त्रिषु स्थानेषु आर्यभाषायाः प्रभावः वर्तते एव। तर्हि पश्यन्तु अत्र आर्यभाषा मध्ये का भाषाः सन्ति? उत्तरीयक्षेत्रे केवलं हिन्दी भाषां वदन्ति। उत्तरभारतं भवन्तः पश्यन्तु, उत्तरप्रदेशं पश्यन्तु, देहल्लीं पश्यन्तु, उत्तराखण्डं पश्यन्तु, तत्र हरियाणा अपि तत्र प्रायतः वदन्ति एव। तथापि एतेषु स्थानेषु प्रायः हिन्दीभाषायाः एव प्रभावः इदानीम् अपि अस्ति। पूर्वक्षेत्रम् अर्थात् ओडिशा, वङ्गाल पुनश्च ओडिशा, वङ्गाल, आसाम् इत्यादिषु स्थानेषु पूर्वीयभाषा, बंगाल मध्ये बंगाली भाषा, ओडिशा मध्ये ओडिया भाषा, आसाम मध्ये अहमिया भाषा। एवं प्रकारेण पूर्वक्षेत्रेषु पूर्वीयक्षेत्रेषु एषा भाषा प्रचलिता एव। तथैव पश्चिमीयक्षेत्रे गुजरात प्रदेशे एवं महाराष्ट्र प्रदेशे, गुजरात प्रदेशे गुजराती भाषा पुनश्च महाराष्ट्र प्रदेशे मराठी अथवा महाराष्ट्री भाषा वदन्ति। किन्तु दक्षिणभागं यदि वयम् एकवारं पश्यामः, दक्षिणभारते प्रायः द्राविडभाषायाः प्रभावः दृश्यते एव। अतः यदा कदापि हिन्दीभाषाम् अनिवार्यरूपेण पाठनाय प्रस्तावः आगच्छति केन्द्रस्तरे, तदा सदा सर्वदा एव एतस्य नियमस्य विरोधः भवति। कारणं किं? दक्षिणभारते द्राविडाः ये सन्ति ते एतस्य विरोधं कुर्वन्ति।
तेषां चिन्तनम् अस्ति यदि हिन्दीभाषा आगच्छति तर्हि किं भवति, द्राविडभाषायाः सम्मानहानि भविष्यति। तर्हि द्राविडभाषामध्ये काः काः भाषाः सन्ति इत्युक्ते आन्ध्रप्रदेश तेलङ्गानायाः भाषा, आन्ध्रप्रदेशः भवतु अथवा तेलङ्गाना राज्यद्वयस्य भाषा भवति एव तेलुगुभाषा। द्वितीय अस्ति तमिळ्नाडुप्रदेशस्य तमिळभाषा, पुनश्च कर्नाटकप्रदेशस्य कन्नडभाषा, कर्नाटकप्रदेशे कन्नडप्रदेशः नास्ति, कर्नाटकप्रदेशस्य कन्नडभाषा, तदनु केरलप्रदेशस्य मलयाळं भाषा, अर्थात् प्रदेशचतुष्टयस्य भाषा अपि द्रविडभाषायाः अन्तर्भुक्ताः सन्ति। आर्यभाषामध्ये अन्ये हिन्दी, वङ्गाली, ओडिया, अहमिया, महाराष्ट्री, गुजराटी एताः भाषाः आर्यभाषायाः अन्तर्भुक्ताः। तथैव तेलुगु, तमिळ्, कन्नड, मलयाळम् एताः भाषाः द्राविडभाषायाः अन्तर्भुक्ताः सन्ति एव। आर्यभाषाः साक्षात् एव उत्पन्नाः, द्राविडभाषाः तस्य माध्यमः इति जनानां वा भारतीय भाषावैज्ञानिकानां मतं वर्तते एव। यदि भारतीय अर्थात् भारतीयभाषाणां विकासविषये यदि वयं इतोपि किञ्चित् लघुरूपेण कालादिसमयविषये यदि चिन्तयामः तर्हि एषः कश्चन कालसम्बन्धीय एव रेखाचित्रं वर्तते। भारतीयभाषापरिवारं पश्यन्तु। अत्र प्रारम्भिकसमये किम् आसीत्, वैदिकसंस्कृतम् आसीत्। प्रारम्भिकसमये वैदिकसंस्कृतम् एव आसीत्। परवर्तिकाले वैदिकसंस्कृतस्य परिवर्तनं भूत्वा अत्र लौकिकसंस्कृतस्य एव प्रयोगः प्रारम्भः जातः एव। परवर्तिसमये प्राचीनभारतीयः आर्यभारतीयानां कालः आर्यभाषाकालः आसीत्। 3000 वर्षपूर्वतः इष्टपूर्व 500 पर्यन्तमेव आसीत्। परवर्तिसमये तदेव आर्यभाषाकालः द्विषु भागेषु विभक्तः भवति। एकः भवति प्राकृतम्, अन्यमेकमस्ति साहित्यिकसंस्कृतम्। प्राकृतभाषा किं भवति, पञ्चभागेषु विभक्ता भवन्ति। एकः भवति पैशाची, शैरशिनी, आर्यमागधी, पुनश्च मागधी प्राकृतं, महाराष्ट्री प्राकृतम्। एवं कथनस्य अभिप्रायः किम् अस्ति, यः कापि भाषा अस्माकम् आसम् अत्र भवन्तः द्रष्टुमर्हन्ति। अत्र 4 भागेषु विभक्तः, किन्तु अत्र काश्मीरभाषाविषये उल्लेखः नास्ति, किन्तु अत्र काश्मीरभाषाविषये एव उल्लेखः अत्र वर्तते एव। अतः 5 भागेषु एतः विभक्तः अस्ति एव। पैशाची प्राकृतं, पुनश्च पैशाखी अपभ्रंश, तदनु लहन्द कश्मीर भाषाद्वयम् उत्पत्तिः भवति एव। तथैव परवर्तिसमये अत्र पश्यन्तु, अर्धमागधी प्राकृतम्, अर्धमागधी अपभ्रंश, एवं प्रकारेण मागधी भाषायाः सृष्टिः भवति। मागधी प्राकृतं, मागधी अपभ्रंशः, वङ्गाल, विहारी, अहमिया, ओडिया, अर्थात् अर्धमागधीतः किं भवति, प्रायः अस्माकम् ओडिया इत्यादि भाषाः उत्पन्नाः भवन्ति एव। तथैव महाराष्ट्री प्राकृतम् अथवा महाराष्ट्री अपभ्रंशः एव भवति, अनन्तरमेव मराठीभाषायाः एव उत्पत्तिः भवति। तथैव शैरशिनी अर्थात् हिन्दीभाषाविषये उल्लेखः नास्ति, हिन्दीभाषा अत्र आगच्छति। हिन्दीभाषा उत्पत्ति शैरशिनी प्राकृतात् एव भवति। शैरशिनी प्राकृतम्, अनन्तरं शैरशिनी अपभ्रंश। परवर्तिकाले शैरशिनी अपभ्रंशः भवति। आधुनिकभारतीय आर्यभाषाकाल 1000 इष्टवित्तः इदानीं पर्यन्तम्। अत्र किं भवति, गुजराती एका भाषा भवति, राजस्थानी पञ्जाबी भवति, पश्चिमी हिन्दी भवति। पश्चिमी हिन्दी अपि भागद्वयं विभक्तः भवति, खडी बोली, ब्रज। इदानीं टक्साली हिन्दी, इदानीन्तन हिन्दी एव इदानीं प्रचलति एव। एतद् भवति शैरशिनी अथवा भाषायां विकासस्य कश्चन क्रमः वर्तते एव। वयं पश्यामः केचन शब्दाः सन्ति, ये शब्दाः सन्ति खलु अन्य भारतीय इतरभाषामध्ये अपि सन्ति, तेषां विषये एव इदानीं सामान्यरूपेण पश्यामः। एषा मूलशब्दः खलु संस्कृतम् अस्ति, किन्तु तेषां भिन्नभिन्ननाम ओडिया, जर्मनी, इङ्ग्राजी, लाटिन् भाषामध्ये अस्ति। अत्यन्तं महत्त्वपूर्णः प्रश्नः, प्रायः एतस्मात् सन्दर्भात् अपि एकः प्रश्नः तु निश्चयेन भवति एव। प्रारम्भिकसमये नाम इति संस्कृतभाषा अस्ति, तस्य ओडिया रूपं भवति नेम्। तथैव जर्मनी मध्ये भवति नेमिन् इति, NAMEN। इङ्ग्राजी भाषायां नेम् इति भवति, लाटिन् भाषायां नामिन् इति भवति। परवर्ती प्रश्नं पश्यन्तु। संस्कृतभाषया मातृ इति शब्दः अस्ति, माता ओडिया भाषया। जर्मनी मुटर् इति भवति, मोदर् इति भवति, मेटर् इति भवति। तथैव पितृ जर्मनी भाषा वेटर् इति वदन्ति, फादर् इति वदन्ति, फातर् इति वदन्ति। अत्र उच्चारणे मम कदाचित् आङ्ग्लक्षेत्रेषु अशुद्धता भवति, अतः भवन्तः अक्षरमेव पश्यन्तु। परवर्ती अस्ति भ्राता,
ब्रदर् इति BRUDR इति वदन्ति, इङ्ग्लजीभाषा व्रदर् इति वदन्ति, फ्राटर् इति लाटिन् भाषा एव अस्ति। परवर्ती मध्ये पश्यन्तु सप्त इति अस्ति, ओडिया भाषा सात इति वदन्ति, जर्मनी भाषा सिवेन् इति वदन्ति, आङ्ग्लभाषा सेवेन्, पुनश्च लाटिन् भाषा सप्तम इति वदन्ति एव। तथैव दुहितृ ओडिया भाषा दुहिता, टोचटर्, डॉक्टर, डटर इति वदन्ति। तथैव द्वि, क्वि, टु, डोव्, अर्थात् अत्र भवन्तः द्रष्टुमर्हन्ति एव, अत्यन्तं महत्त्वपूर्ण एव विषयः अस्ति, तदपि भवन्तः स्क्रीन्शाट् ग्रहीतुमपि अर्हन्ति एव। एतत् सर्वं वर्तते अस्माकं भाषायाः उत्पत्ति, अर्थात् संस्कृतभाषातः अन्यभाषा यथा उत्पन्नाः एतस्मिन् विषये एव ते ज्ञानमेव प्राप्नुवन्ति एव। सम्प्रति सामान्यरूपेण पश्यामः आर्यभाषां प्रति संस्कृतस्य अवदानं। संस्कृतस्य एकं शब्दः अस्ति मानवः इति, यस्य हिन्दीभाषा अर्थं भवति, हिन्दीभाषा वदन्ति यत् मानव, असमीया वा द्वारा मनुः, बङ्गाली मानुष, आङ्ग्ल मध्ये मेन्, गुजराती मध्ये मानस, पुनश्च कन्नडे मध्ये मनुष्य इति। तथैव अन्यभाषाणां विषये अपि अत्र लिखितमस्ति। एतस्मिन् विषये अहम् अधिकम् अत्र चर्चां न करोमि एव। परवर्ती समये यदि कदाचित् समयः भवति चेत् एतस्मिन् विषये चर्चां कुर्मः। भवन्तः एतस्य स्क्रीन्शाट् अपि स्वीकर्तुम् अर्हन्ति एव। भवन्तः टेलिग्राम् मध्ये अपि न सन्ति चेत् टेलिग्राम् मध्ये प्रविशन्तु। तत्र अहं प्रत्येकस्य दिनस्य अपि टेलिग्राम् अप्लोड् करोमि। तत्र प्रतिदिनं PDF यत्किमपि भवति तत्सर्वं तत्र एव अप्लोड् करोमि एव। परवर्ती संस्कृतभाषायाः महत्त्वविषये सामान्यविषयरूपेण वदामि। अधिकाधिक विश्वस्तरे संस्कृतस्य किं महत्त्वम् अस्ति, ततः पूर्वं सामान्यरूपेण संस्कृतविषये संस्कृतभाषायाः प्राचीनतमरूपं भवति छन्दः। अष्टाध्यायी इति ग्रन्थं तु वयं जानीमः एव, व्याकरणसम्बन्धी ग्रन्थः वर्तते। तस्य रचनाकारः महर्षि पाणिनिः भवति। तस्य नाम अपि केचन अष्टाध्यायीत्मकः इति वदन्ति, यतोहि अष्ट अध्यायाः सन्ति, अतः अष्ट अध्यायात्मकः इति वदन्ति। व्याकरणस्य जनकः अपि केचन वदन्ति, यतोहि ततः पूर्वं व्याकरणस्य उन्नतिः तथा न आसीत्, अतः केचन जनाः तं व्याकरणजनकः इति अपि वदन्ति। व्याकरणशास्त्रविषये यदि पश्यामः तर्हि ऐन्द्र, चान्द्र, काशकृत्य, स्फाटायन, शाकली एवं प्रकारेण व्याकरणपरम्परा एव अत्र संस्कृतव्याकरणजगते वर्तते। एकवारं यदि वयं कुमारसम्भवं पश्यामः तत्र द्रष्टुं पारयामः, भारतस्य भौगोलिकस्थितिविषये तत्र वर्णितः उल्लिखितः अस्ति एव। विश्वस्तरे ये खलु महान् विद्वान् जनाः सन्ति, तेषां संस्कृतं प्रति रुचिविषये सामान्यरूपेण पश्यामः। भारतस्य प्रतिष्ठे द्वे संस्कृतं संस्कृति तथा इति वाक्यं तदा एव H.S. विल्सन् महोदयः वदति। पुनश्च ऋग्वेदस्य सायणभाषस्य अनुवादकारः भवन्ति मार्क्स् मुलर् एव, तत्र सायणभाषस्य अनुवादं करोति। पुनः संस्कृत इंग्लिश डिक्शनरी MM विल्सन् महोदय 1851 तमे वर्षे एव रचनां कुर्वन्ति। परवर्ती समये यदि तथैव वयं पश्यामः, कोल्कता मध्ये आङ्ग्लशासकानां समये एव कोल्कता संस्कृतमहाविद्यालयस्य एव निर्माणं भवति 1783 तमे वर्षे। पुनश्च श्रीमद्भगवद्गीता पुनश्च हितोपदेशस्य अपि अनुवादं भवति 1785 तमे वर्षे, यस्य रचनाकारः भवन्ति चार्ल्स विल्किन् महोदयः एव। तथैव अभिज्ञानशाकुन्तलमेव वयं जानीमः, यस्य आङ्ग्लानुवादं भवति 1789 तमे वर्षे सार् जोन्स् महोदयेन। पुनश्च 1791 तमे वर्षे जॉर्ज फास्टन् महोदय एव अभिज्ञानशाकुन्तलस्य जर्मनी भाषायां अनुवादं कुर्वन्ति। तदुपरान्त एव 1852 तमे वर्षे एव जर्मनी संस्कृतशब्दकोशस्य अपि परवर्ती समये अपि प्रकाशनं भवति, यतोहि तत्र जर्मनी प्रदेशे ये जनाः संस्कृतं पठितुम् अधिकम् इच्छन्ति, तस्मात् कारणात् एव। इदानीं पश्यामः विगतवर्षे ये खलु प्रश्नाः आसन्, मुख्यतः 2016, 18, 20 मध्ये ये प्रश्नाः एतस्मात् सन्दर्भात् आसन्, तेषां विषये सामान्यरूपेण चर्चां कुर्मः एव। संस्कृतस्य नामन् शब्दः जर्मनी भाषायां किं भवति? नामिन्, नमीन्, नेम्, एनेमे, नाम। सम्यक् उत्तरं ये जानन्ति वक्तुम् अर्हन्ति एव। अत्र सम्यक् उत्तरं भवति नामिन् इति, यतोहि एतद् लाटिन् मध्ये अस्ति, अनन्तरं नेम् इति आङ्ग्लभाषा एव वर्तते एव, नाम तु नास्ति एव। मार्क्स् मुलरेण 1857 मध्ये ख्रीष्टाब्दे कस्य प्रकाशनं कृतं? ऋग्वेद, यजुर्वेद, सामवेद, अथर्ववेदः। सम्यक् उत्तरं ये जानन्ति वक्तुम् अर्हन्ति एव।
अत्र सम्यक् उत्तरं भवति ऋग्वेदः इति। ऋग्वेदस्य एव 1857 तमे वर्षे एव माक्स् मुलर् महोदयः अनुवादमेव प्रकाशनमेव करोति एव। परवर्ती प्रश्नः अस्ति नाम इत्यस्य इङ्ग्राजीरूपं किम्? 2018 तमे वर्षे एव अयं प्रश्नः एव आसीत् अथवा 19 वर्षे एव। नेम् इति नाम इत्यस्य इङ्ग्राजीरूपं किम्? अत्र सम्यक् उत्तरं भवति नेम् इति। यतोहि नामनीति तु नास्ति एव अत्र, किन्तु एतदासीत् खलु अस्माकं जर्मनी मध्ये, एतद् लेटिन् भाषा मध्ये एव अस्ति, अतः सम्यक् उत्तरम् अत्र भवति नेम् इति, इङ्ग्रजी भाषा मध्ये अस्ति। परवर्ती प्रश्नः अस्ति त्रिभाषासूत्रं कस्मिन् वर्षे प्रणीतम्? इतोपि महत्वपूर्ण प्रश्नः अस्ति। त्रिभाषासूत्रविषये 1956 तमे वर्षे एव त्रिभाषासूत्रां विषये त्रिभाषासूत्रस्य एव प्रकाशनं भवति। यतोहि 1952-53 तमे वर्षे एव माध्यमिकशिक्षा इत्यस्य अथवा मुदलियोर् आयोगस्य निर्माणं भवति। तस्मिन् काले एव माध्यमिकशिक्षापरिषदकाले एव ते वदन्ति यत् संस्कृतं विद्यालयस्तरे पाठनाय, परवर्ती समये त्रिभाषासूत्रमेव विद्यालयस्तरे पाठनाय संस्कृतशिक्षा आयोगस्य एव निर्माणं भवति। परवर्ती प्रश्नं प्रति गच्छामः। भारतस्य प्रतिष्ठे द्वे संस्कृतं संस्कृति तथा इति वाक्यं कः उक्तवान्? माक्स् मुलर्, विल्सन्, मोनियर् विल्मियस्, मैक्रोडेन्युल्। सम्यक् उत्तरम् अत्र भवति। ये जानन्ति वक्तुमपि अर्हन्ति। यतो माक्स् मुलर् श्रीमद्भगवद्गीतायाः क्षम्यतां ऋग्वेदस्य अनुवादकारः भवति। अत्र सम्यक् उत्तरं भवति विल्सन् महोदय इति। अग्रे इदानीं पश्यामः। भाषापरिवारस्य 100 वर्गमध्ये अन्तर्भुक्ता अस्ति। भाषापरिवारस्य 100 वर्गे कः अन्तर्भुक्तः भवति? ईरानी भाषा। अत्र सम्यक् उत्तरं भवति ईरानी भाषा एव भाषापरिवारस्य 100 वर्गमध्ये संश्लिष्टा अस्ति। यतो जर्मनी भाषा पुनश्च ग्रीक् भाषा, अत्र ग्री इति अवत्, ग्रीक् भाषा इङ्ग्रजी केण्टुम् वर्गमध्ये एव संश्लिष्टाः सन्ति। वर्गद्वयम् अस्ति भारोपीयपरिवारस्य 100 वर्ग केण्टुम् वर्ग। केण्टुम् वर्गे एताः तिस्रः भाषाः सन्ति, किन्तु ईरानी भाषा एव संश्लिष्टा नास्ति एव। परवर्ती प्रश्नं प्रति गच्छामः। संस्कृतभाषायाः प्राचीनं रूपं किं? संस्कृतभाषायाः प्राचीनं रूपं भवति छन्दः एव। संस्कृतभाषायाः प्राचीनं रूपं भवति एव। परवर्ती प्रश्नं प्रति गच्छामः। कस्य प्रतिष्ठे द्वे संस्कृतं संस्कृति तथा? अत्यन्त सरलः प्रश्नः एव। भारतस्य प्रतिष्ठे द्वे संस्कृतं संस्कृति तथा। परवर्ती प्रश्नः अस्ति आर्यभाषा मध्ये अन्तर्भुक्ता तेलुगुभाषा, तमिळभाषा, ओडियाभाषा, कन्नडभाषा। अत्र सम्यक् उत्तरं यदि वयं वदामः, अत्र सम्यक् उत्तरं भवति ओडियाभाषा। यतोहि द्राविडभाषा मध्ये तेलुगुभाषा आगच्छति, तमिळभाषा आगच्छति, कन्नडभाषा आगच्छति, किन्तु ओडियाभाषा पूर्व भारतक्षेत्रे एव एतस्य प्रयोगः भवति। पूर्वक्षेत्रे अहमीय, वङ्गाली, ओडिया, पुनश्च उत्तरक्षेत्रे हिन्दी, पश्चिमक्षेत्रे अस्माकम् अन्य या कापि भाषा सन्ति ताः अत्र प्रचलिताः एव भवन्ति एव। अन्तिमे इत्युक्ते तत्र महाराष्ट्र पुनश्च गुजरात प्रदेशस्य भाषा मराठी पुनश्च गुजराती भाषा पश्चिमवर्गे एव आगच्छन्ति। अत्र सम्यक् उत्तरं भवति ओडिया भाषा इति। ओडिया भाषा एव आर्यभाषा मध्ये एव भवति एव। परवर्ती प्रश्नः अस्ति 1785 मिते वर्षे गीतायाः आङ्ग्लानुवादं कः कृतवान्? विल्सम् जोस्, चार्ल्स् विल्किन्स्, जॉर्ज फस्टन्, कीत्। सम्यक् उत्तरं ये जानन्ति वक्तुम् अर्हन्ति एव। श्रीमद्भगवद्गीतायाः आङ्ग्लानुवादकः कः आसीत्? अत्र सम्यक् उत्तरं भवति चार्ल्स् विल्किन्स् महोदय। चार्ल्स् विल्किन्स् महोदय एव 1785 तमे वर्षे श्रीमद्भगवद्गीता पुनश्च हितोपदेश ग्रन्थद्वयस्य एव अनुवादं कुर्वन्ति एव। मित्राणि एते एव केचन अत्यन्त परीक्षोपयोगिनः प्रश्नाः आसन्। ये खलु पूर्वमपि बहुवारं परीक्षासु अपि आसन्। अतः चिन्तयामि एतत् सत्रं भवतां सर्वेषां कृते अत्यन्तं हितकरम् आसीत्। अतः विरमामि अत्रैव, पुनः मिलामः आगामि सत्रे। तावत्पर्यन्तं नमस्कारः। जयतु भारतं, वदतु संस्कृतं, वन्दे मातरं। धन्यवादः मित्राणि।